श्री गुरुभ्यो नमः। हरिः ओम्। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। नमः सर्वेभ्यः। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य संस्कृत दर्शन विभागेन विद्युदन्तर्जाल माध्यमेन ऑनलाइन आयोजिते अस्मिन् संस्कृत सप्ताह पालनोत्सवे भवतां सर्वेषां स्वागतम्। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानमिदं वेलुड मठस्य परम पवित्र प्रदेशे मानित विश्वविद्यालयत्वेन डीम्ड यूनिवर्सिटी रूपेण विराजते। नवयुगाचार्याणां श्रीमद्विवेकानंद स्वामिचरणानां कृपाशीर्भिः धन्योऽयं विश्वविद्यालयः छात्राध्ययनरूपेण शास्त्रार्थसंशोधनरूपेण च ज्ञानयज्ञेन स्वात्मप्रभावं प्रकाशयति। अस्य शोधसंस्थानस्य वेलुड परिसरे स्थितः संस्कृतदर्शनविभागः अध्येतॄणाम् अध्यापकानां च नवनवीनप्रतिभाप्रस्फुरणार्थं यथावसरं समुचितान् कार्यक्रमान् काले काले आयोजयति। अधुना संस्कृत सप्ताहे संस्कृत दिनपालनम् उपलक्ष्य वयं सर्वेपि अत्र विद्युदन्तर्जाल माध्यमेन ऑनलाइन सम्मिलिताः। अहं देवज्योति कुण्डुः भवतां सर्वेषां स्वागतं व्याहरामि। कार्यक्रममिमं पावन वेदमन्त्रपाठेन प्रारभामहे। सम्प्रति वेदमन्त्रोच्चारणाय सम्प्रार्थ्यन्ते प्रियमित्राणि देवकुमारपूजारी, अनिमेषरायः, अनुपममाइतिः, प्रभातकुमारमण्डलश्च। इमे पठिष्यन्ति शान्तिमन्त्रं, ऋग्वेदीयं श्रद्धासूक्तं च। श्री गुरुभ्यो नमः। हरिः ओम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। हरिः ओम्। अथ ऋग्वेदीयं श्रद्धासूक्तम्। अस्य सूक्तस्य श्रद्धाकामायनी ऋषिः अनुष्टुप् छन्दः। श्रद्धादेवता ब्रह्मयज्ञजपादौ विनियोगः। हरिः ओम्। श्रद्धयाग्निः समिध्यते श्रद्धया हूयते हविः। श्रद्धां भगस्य मूर्धा निवाचसा वेदयामसि। प्रियं श्रद्धे ददतः प्रियं श्रद्धे दिदासतः। प्रियं भोजेषु यज्वस्विदं महोदितं कृते यथा देवा असुरेषु श्रद्धा मुगरेषु चक्रिरे। एवं भोजे सुयज्वस्वस्माकमुदितं कृते श्रद्धां देवा यजमाना वायुगोपा उपासते। श्रद्धा
कूत्या श्रद्धया विन्दते वसो श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परे श्रद्धां सूर्यस्य निमृचि श्रद्धे श्रद्धापये हनः हरिः ओम्। घनगम्भीरं वेदघोषं कृतवद्भ्यः प्रियेभ्यः सुहृद्भ्यः धन्यवादाः। जगति विद्यमानासु सर्वासु भाषासु प्राचीनतमा इयं संस्कृतभाषा। वैदिकयुगे यया भाषया वाग्व्यापाराः प्राचलन्, यया भाषया देवताः भाषन्ते, यया च भाषया महाकवयः महाकाव्यानि व्यरचयन्, सेयं संस्कृतभाषा वेदकालात् सम्प्रत्यपि गौरवमयी वरीवृत्यते। अस्याः ऐश्वर्यमय्याः संस्कृतभाषायाः महिमानं प्रचारयितुं प्रसारयितुं च संस्कृतसप्ताहः अस्माभिः अनुष्ठीयमानः। श्रावणमासस्य पूर्णिमातिथिः संस्कृतदिवसत्वेन विश्वस्मिन् विश्वे आचर्यते। अस्याः पूर्णिमातिथेः पूर्वविद्यमानान् 3 दिवसान् परञ्च विद्यमानान् 3 दिवसान् आदाय 7 दिवसान् अधिव्याप्य संस्कृतसप्ताहः सम्पद्यते। संस्कृतसप्ताहे 7 दिवसान् व्याप्य विविधसंस्थाभिः नाटकं, गानं, काव्यपाठः इत्यादयः विविधकार्यक्रमाः आयोज्यन्ते। सम्प्रति विवेकानन्दविश्वविद्यालयस्य अस्य संस्कृतदर्शनविभागे शास्त्राध्ययननिरतैः अस्माभिः सारस्वतोपासकैः विद्युदन्तर्जालमाध्यमेन ऑनलाइन संस्कृतदिवसम् उपलक्ष्य अयं लघुकार्यक्रमः प्रकल्पितः। सेयं प्रकल्पना शुभाय भवतु इति श्री शारदा सम्प्रार्थ्यते। सर्वेषां पूज्यानां यतिवराणां सम्मान्यानां विदुषामध्यापकानां च शुभाशिषः सम्प्रार्थ्यन्ते। सम्प्रति अस्माकं संस्कृतदर्शनविभागस्य अध्यापकः श्रीमान् राकेशदासमहोदयः स्ववचोभिः कार्यक्रमस्य अस्य सार्थक्यं प्रतिपादयति। ओम स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। सर्वेभ्यः सुस्वागतम्। सर्वभाषाणां प्रसूतिस्वरूपा विशिष्य सर्वासामपि भारतीयभाषाणां जननी स्वरूपा जगतः प्राचीनतमा इयं भाषा संस्कृतभाषा। तस्याः संस्कृतभाषायाः प्रचाराय प्रसाराय प्रतिवर्षं श्रावणमासस्य पूर्णिमातिथौ संस्कृतदिनाचरणं क्रियते। श्रावणपूर्णिमातः पूर्वं दिनत्रयं, श्रावणपूर्णिमातः अनन्तरं दिनत्रयम् इति आहत्य 7 दिनेषु संस्कृतसप्ताहाचरणमपि सर्वकारीयघोषणानुसारं सामाजिकैः क्रियते। समग्रजगत्यां विविधेषु प्रतिष्ठानेषु, विविधविश्वविद्यालयेषु, विश्वविद्यालयानां महाविद्यालयानां संस्कृतविभागेन संस्कृतसप्ताहः सुमहता आडम्बरेण आचर्यते।
एवमेव अस्माकम् अस्य विश्वविद्यालयस्य संस्कृतदर्शनविभागेन प्रतिवर्षं संस्कृतसप्ताहाचरणं क्रियते। दिने च विशिष्टकार्यक्रमाः आयोज्यन्ते। किन्तु महामारी कारणात् सम्प्रति स्वस्वगृहे स्थित्वा एव आचार्याः पाठदानं कुर्वन्ति। छात्राः अपि स्वस्वगृहे स्थित्वा एव पाठं गृह्णन्ति इति कारणेन न अन्येषु वर्षेषु इव अस्मिन् वर्षे संस्कृतसप्ताहस्य आचरणं कर्तुं शक्तमिति कृत्वा आभासीयमाध्यमेन अयं कार्यक्रमः उपस्थाप्यते। यथा छात्राः स्वयमेव स्वस्वरुचिमनुसृत्य संस्कृत विषयक कार्यक्रमान् स्वयमेव चिन्तयित्वा सम्पादितवन्तः। अस्मभ्यं च चलचित्राणि प्रदत्तवन्तः। तेषामेव चलचित्राणां संकलनात्मकम् इदं चलचित्रं भवतां पुरस्तात् उपस्थाप्यते। न केवलं सप्ताहे एते एव कार्यक्रमाः ये भवतां पुरस्तात् उपस्थाप्यन्ते ते एव अस्माभिराचरिता इति अन्येपि बहवः कार्यक्रमाः छात्रैः अध्यापकैश्च सुष्ठु आयोजिताः सन्ति। अपि च न केवलं सप्ताहव्यापी कार्यक्रमः अस्माकं विभागेन ऐषमः संस्कृत सप्ताहमतिरिच्य संस्कृत मासाचरणमेव कृतं। विविध शास्त्राणाम् आभासीय माध्यमेन अध्यापनम्, अभ्यासः, अध्ययनम् इत्यादिभिः विविधैः शैक्षणिक कार्यक्रमैः स्वामिभिः विवेकानन्दपादैः असकृत् उक्तमासीत् यत् भारतस्य समाजस्य च सर्वांगीण प्रगतये संस्कृत भाषायाम् उपनिबद्धाः तत्त्वविशेषाः जनानां पुरस्तात् उपस्थापनीयाः। सहजतया सरलगिरा अपि च संस्कृत भाषायाः अपि सुमहती चर्चा अपेक्षिता। स्वामिनाम् इदमेव वचनं मनसि कृत्य अस्माकं विश्वविद्यालयस्य ज्येष्ठानां स्वामिपादानां प्रेरणया अस्माकम् अस्य विभागस्य विभागाध्यक्षाणां पूज्यानां स्वामी जपसिद्धानंद महाराजानां मार्गदर्शनेन संस्कृत भाषायां निबद्धानां शास्त्राणां अभ्यासद्वारा संस्कृत भाषायां निबद्ध तत्त्वस्य लोके प्रचारः तथा संस्कृत सप्ताहाचरणं तद्वारा संस्कृत भाषायाश्च सुमहान् प्रचारः अस्माभिः उपकल्पितः अस्ति। अस्मिन् कार्यक्रमे प्रत्यक्षतः परोक्षतया च भागं गृहीतवद्भ्यः सर्वेभ्यः विभागपक्षतः विश्वविद्यालयपक्षतश्च कार्तज्ञं निवेदयामि। ये छात्राः
एवं महामारी समये स्वगृहे स्थित्वा विविधानि कष्टानि सोढ्वा अपि इत्थं कार्यक्रमं सम्पादितवन्तः। ते सर्वे श्लाघनीयाः। संस्कृत मातुः कृपया अस्माकं विभागे एतादृश ज्ञानयज्ञात्मक कार्यक्रमः सर्वदा प्रसृतः भवतु। वयं च संस्कृत मातृसेवायां सर्वदा निरता भवेम इति भगवन्तं सम्प्रार्थ्य अत्रैव विरम्यते। जयतु संस्कृतम्। सर्वेभ्यो नमः। संस्कृतदिवसः कदा कथं किमर्थं च पाल्यते, किं वा अस्य कारणम् इत्येतादृशान् विषयान् आधारीकृत्य भाषणं कृतवते श्रीमते राकेशमहोदयाय धन्यवादाः। अधुना केनचित् मधुरगीतेन अस्माकं मनांसि रञ्जयितुं सैकतमोहान्तः सम्प्रार्थ्यते। जय शङ्ख गदाधर नीलकलेवर दीनवनाम्बर
मधुरगीतोपस्थापकाय सैकताय धन्यवादाः। संस्कृतवाङ्मये वेदानां स्थानं सर्वोपरि वर्तते। वेदाः भारतीयानाम् आद्याः धर्मग्रन्थाः। भारतीया संस्कृतिः सभ्यता च तान् आधारीकृत्यैव विराजेते। वेदानामेव सारभूतो भागः उपनिषत् इत्युच्यते। सम्प्रति अद्यत्वे उपनिषदां माहात्म्यम् इति विषयं प्रस्तौति अनीककुमारदासः। श्री गुरुभ्यो नमः। संस्कृत सप्ताहं समुपलक्ष्य समायोजिते शुभेस्मिन् सांस्कृतिकानुष्ठाने सर्वेभ्यः सश्रद्धं प्रणामाः। संस्कृतम् इति मे उच्चतरशिक्षाविषयः इति श्रवणादेव यत्र तस्य संस्कृतच्छात्रस्य मौर्घ्यं बौद्धिकदौर्बल्यं वा अनुमीयते तत्र उपनिषदां का कथा। एवं स्थितावपि संस्कृतपठितृषु केचन एव श्रद्धया उपनिषदः ज्ञातुं प्रवर्तन्ते। तेषु च धीराः अङ्गुलिगण्याः एव। किन्तु वस्तुतः अद्यत्वे अस्मिन् कलियुगस्य उपान्त्यपर्याये उपनिषदां ज्ञानम् अत्यन्तम् आवश्यकम्। अतः इहास्मिन् अनुष्ठाने उपनिषदां माहात्म्यम् अद्यत्वे कथमस्ति इति विषयाधारेण किञ्चित् भाषितुं प्रयते। वेदमूला हि अस्माकं संस्कृतिः। वेदानुसारिणी अस्मिन् सनातने धर्मे द्वैताद्वैतविशिष्टाद्वैतादिसिद्धान्ताः सुस्पष्टं वर्णिताः। अपौरुषेयः वेदः प्रत्येकमपि मन्त्रब्राह्मणारण्यकोपनिषद्भेदेन चतुर्धा विभक्तः। आरण्यकादीनां समस्तवेदानां साररूपा उपनिषद् आत्मज्ञानस्य प्रतिपादिका। उपनिषदः वेदान्तपदेनापि अभिधीयन्ते। वेदानाम् अन्ते अन्तिमभागे पठितत्वात् वेदानां सारः अन्तः सारविषयः इत्यर्थे च उपनिषदां वेदान्तेति आख्या। उपनिपूर्वकात् षड्धातोः क्विपि उपनिषत् इति रूपम्। उपनिषदः शताधिकाः सन्ति चेदपि दशानाम् उत एकादशानामेव उपनिषदां प्रामाण्यं पण्डितैः स्वीक्रियते। तथा हि कारिका ईशकेन कठप्रश्नमुण्डमाण्डुक्यतित्तिरिः ऐतरेयञ्च छान्दोग्यं बृहदारण्यकं दश। एताः विहाय अपि केचन श्वेताश्वतरोपनिषदमपि प्रामाणिकत्वेन परिगणयन्ति। इदानीम् अत्र आलोच्यमिदं यत् किमर्थम् उपनिषदं पठेयम् इति। वस्तुतः हिन्दूनां कृते अयं प्रश्नः रवेः प्रकाशनकर्तृत्वे हेत्वन्वेषणवद् भाति। भोजनादिवत् स्वाध्यायः वेदोच्चारणं नित्यं कर्म एव। अतः तद्विषये शङ्का एव न स्यात्। तथापि आधुनिकाः पाश्चात्यानुकारिणः अद्यतनीयाः तु स्वधर्मगौरवं विस्मृत्य विज्ञानमेव विश्वसन्ति। आधुनिकं विज्ञानञ्च चार्वाकवत् प्रत्यक्षमेव स्वीकुर्वन्ति। तेन अनुमानोपमानशब्दादिगम्याः सूक्ष्मदार्शनिकविषयाः तैः व्यर्थप्रलापवत् तिरस्क्रियन्ते। अयि भोः, कदाचित् चिन्तितं युष्माभिः यत् किमर्थं तव जन्म जातं? प्रायः वदेत् जगतः नियमानुसारं पितुः औरसात् जातमिति। अयि भो चार्वाक, किमर्थं तव जन्म अत्रैव जातम्? आम्बानी महोदयस्य गृहे अपि भवितुं शक्यते स्म। किमर्थं तव जन्म अस्मिन् भारतदेशे एव जातम्? अन्यत्रापि भवितुम् अर्हति स्म। अयि भोः, किमेतत् कदापि चिन्तितं यत् यत्र सामान्यस्य कस्यचिदपि वस्तुनः निर्माणे कश्चन कर्ता अवश्यं भवति, तत्र समग्रस्यास्य जगतः अपि कश्चन कर्ता अवश्यं स्यात्? तर्हि सा कः? अयि भोः, एतत् ज्ञायत एव यत् माध्याकर्षणबलेन महाकर्षबलेन च पृथिव्यादिग्रहाः सूर्यं परितः भ्रमन्ति। किन्तु वैज्ञानिकदृष्ट्या तु सूर्यः तेजःपिण्डमात्रम्, अर्थात् जडवस्तु। तर्हि अवश्यं कश्चन स्यात् यः एतत् सर्वं परिचालयति। सः कः? अत्रेदानीं कश्चन कुतार्किकः वदेत्, अस्तु नाम कश्चन, किन्तु तेन अस्माकं को लाभः? तं प्रति उच्यते, लाभः अस्ति भोः, तच्च युष्माभिः ज्ञायते एव। स्वस्वनित्यकार्यात् अवसरः लभ्यते चेत् कदाचित् एकान्ते चिन्तयतु। आजन्मनः इदानीं यावत् यद्यत् कृतं यद्यच्च क्रियमाणं वर्तते
तेन वस्तुतः कोऽपि लाभः भवति वा? लोकनियमानुसारं जन्म ततश्च भावविकारक्रमेण अन्ते अपक्षयः मृत्युः तावदेव अस्ति। वस्तुतः सर्वेषां तथैव अस्ति। शिशोः जन्मानन्तरमेव सम्पर्काः कल्प्यन्ते। ततस्तस्य शिक्षारम्भः, मित्रलाभः, यूनत्वं, वृत्तिः, विवाहः, सन्ततिः, सन्ततिपरिपालनं, पितृपरिपालनं, क्रमेण वार्धक्यं, ततः मृत्युः इति क्रमः। एतन्मध्ये प्रतिमुहूर्तं सर्वत्र दुःखमेव अस्ति। मध्ये कदाचित् वृत्तिलाभात्, प्रियालाभात्, इष्टवस्तुलाभात् वा क्षणिकं सुखं लभ्यते चेदपि शीघ्रमेव तत्रापि दुःखमुत्पद्यते। तर्हि एतावन्मात्रस्य सुखस्य कृते किम् आजन्मनः मरणपर्यन्तं तावत् दुःखं सहते? जन्म एव नापेक्षते, अस्मात् जननमरणचक्रात् मुक्तिः अपेक्षते। सा च मुक्तिः सर्वस्रष्टुः ब्रह्मणः ज्ञानेनैव भवति। एतदवगन्तुं प्रथमम् अस्य जगतः निस्सारत्वम् अनुभवितव्यम्। सद्गुरोः सकाशात् उपनिषदध्ययनेन ब्रह्मविषयकोपदेशग्रहणम् अपेक्षितम्। एवं सद्गुरोः सकाशात् उपनिषत्सारोपदेशश्रवणेन ब्रह्मज्ञानं न भवति चेदपि न्यूनातिन्यूनं सामयिकदुःखेषु मानसिकम् उद्विग्नत्वं, चाञ्चल्यं वा स्ववशे स्थापयितुं शक्यते इति मे अनुभवः। अतः यद्यपि जन्मादिमरणान्ते जीवने प्रत्यक्षतः उपनिषदां तथा उपयोगिता नास्ति इति प्रतीयते, किन्तु वस्तुतः तासां महत् माहात्म्यं वर्तते। उपनिषदां शिक्षणं यस्मात् कालात् क्रमशः न्यूनं जायमानं वर्तते, ततः एव क्रमशः सामाजिककलहः, लोभः, द्वेषः, हिंसनम् इत्यादीनि दुष्कर्माणि वर्धमानानि सन्ति। इदानीं यदि पुनः उपनिषन्निहितं ज्ञानं जनेषु भवति, तदा जनाः अपकर्मणः स्वतः एव निवर्तन्ते। अतः अस्माभिः उपनिषत्सु श्रद्धावद्भिः भाव्यं, न च तथा श्रद्धावद्भिः यथा उपनिषद्ग्रन्थं मन्दिरे संस्थाप्य तत्पूजनं क्रियेत। अवश्यं तत्र अर्थादिज्ञानपुरस्सरं पाठः अपेक्षते। इत्येवम् उपनिषदाम् उपयोगितां माहात्म्यं च संक्षेपेण प्रदर्श्य अत्रैव वाग्व्यापारात् विरम्यते। नमो नमः। किन्नाम उपनिषत्, किमर्थम् अस्माभिः उपनिषदां तत्त्वानि ज्ञातव्यानि, किञ्च तासां माहात्म्यम् इति सर्वमपि अनीकेन सुष्ठु प्रतिपादितम्। तस्मै धन्यवादाः। हिन्दूनां धार्मिकग्रन्थः महाभारतम्। भारतीयसंस्कृतेः स्वरूपम् अत्रैव प्राप्यते। संस्कृतसाहित्यस्य सर्वश्रेष्ठो ग्रन्थः श्रीमद्भगवद्गीता अस्यैव अंशः। सर्वासामपि उपनिषदां सारभूतम् अस्ति इदं गीताशास्त्रम्। भगवतः श्रीकृष्णस्य अर्जुनाय प्रदत्ताः उपदेशाः अस्मान् कर्तव्याकर्तव्यविचारं बोधयन्ति, स्वस्वरूपावगमने प्रवर्तयन्ति च। एतादृशस्य महिमान्वितस्य गीताशास्त्रस्य पुरुषोत्तमयोगाख्यस्य 15 पाठाय सौभिकपात्रः सम्प्रार्थ्यते। ॐ नमो भगवते वासुदेवाय। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अथ 15. श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखमश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रबालाः। अधश्च मूलान्यनुसन्ततानि
कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् अशङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षते शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकम् गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमो पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मात्क्षरमतीतोऽहमक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। श्रीमद्भगवद्गीतायाः पुरुषोत्तमयोगाख्यस्य पञ्चदशाध्यायस्य पाठं कृतवते सौभिकाय धन्यवादाः। अधुना तु श्रावणी पूर्णिमायाः समयः। किञ्चित् कालात् परमेव आश्वयुजमासे श्री श्री दुर्गा पूजा भविता। जगन्मातरं श्री श्री दुर्गां स्मरन्तः वयं श्री श्री चण्डी स्तोत्रपाठं करिष्यामः।
सम्प्रति तत्पाठाय नित्यगोपालपात्रः सम्प्रार्थ्यते। अथ तन्त्रोक्तं रात्रिसूक्तम् ॐ विश्वेश्वरीं जगद्धात्रीं सिद्धिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं षट्कारः स्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सृज्यते जगत् त्वयि तत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरे प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं हृस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्किनी चापिनी बाण भूषण्डी परिघायुधा सौम्या सौम्यतरा शेष सौम्यभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद् वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा यया त्वया जगत् स्रष्टा जगत् अत्यर्थियो जगत् सोऽपि निद्रावशं नीतस्कस्त्वां स्तोतुमिहेश्वरः विष्णुशरीरग्रहणमहमीशान एव च कारितास्तेजतोतस्त्वां तस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारे देवि संस्तुता मोहयैतोदराधर्षो वसुरो मधुकैटभौ प्रबोधं च जगत्स्वामी नियतामुच्चतो लघु बोधश्च क्रियतामस्य हन्तुमेतो महासुरौ। श्री श्री चंडी पाठेन देवी स्तुतिं कृतवते नित्यगोपालाय धन्यवादाः। वयं सर्वेपि जगद्गुरुन् श्री शंकराचार्यान् जानीमः। ते अद्वैत वेदांत सिद्धान्तानां प्रतिष्ठापकाः। भारतभूमौ चतुर्षु दिक्षु चत्वारः मठाः तेन प्रतिष्ठिताः। सम्प्रति तेषां विषये किञ्चित् प्रतिपादनाय अपूर्वदासः, कार्तिकरुइदासः, सोमनाथवर्मणः, सुजयवर्मणश्च सम्प्रार्थ्यन्ते। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तं पुनः पुनः। नमो नमः। अस्मिन् अवसरे सनातनधर्मविकासार्थम् आचार्य श्रीमत्शङ्करभगवत्पादनिर्मितस्य मठचतुष्टयस्य विषये आलोचयामः। आचार्येण भारतवर्षम् आध्यात्मिकदृष्ट्या परिपूरयितुं चतुर्दिशि मठचतुष्टयं निर्मितम्। अधुना एकैकं मठविषये क्रमेण आलोचयामः। तत्र शारदामठविषये अहं विशेषेण कथयामि। शारदामठं नायः। मठमिदं गुजरातप्रदेशस्य द्वारकाधामे अवस्थितम्। इदं द्वारकामठम् इति नाम्नापि अभिधीयते। अस्य मठस्य प्रथमाचार्यः हस्तमलकः इति। सः आचार्यस्य चतुर्षु प्रधानशिष्येषु अन्यतमः अस्ति। अयं मठः सामवेदे अर्पितः। किञ्च अस्य मठस्य महावाक्यं भवति तत्त्वमसि इति। अत्र पूज्यः देवः अस्ति सिद्धेश्वरः, किञ्च देवी अस्ति भद्रकाली। अस्य मठस्य
तीर्थस्थानं भवति गोमतीर्थः। अस्य मठस्य सम्प्रदायः अस्ति कीटबारः। तद्विषये प्रसिद्धं श्लोकमिदं। कीटादयो विशेषेण वार्यन्ते यत्र जन्तवः भूतानुकम्पया नित्यं कीटबारस्य उच्यते। किञ्च स्वरूपनाम्ना ब्रह्मचारी अस्मिन् मठे दृश्यते। तद्विषये उच्यते स्वस्वरूपं विजानाति सधर्मं परिपालकः स्वानन्दे क्रीडते नित्यं स्वरूपो वटुरुच्यते इति। आचार्यनिर्मितस्य दशनामीसम्प्रदायस्य भेदद्वयम् अत्र दृश्यते। तद् यथा तीर्थः आश्रमः च। तत्र तीर्थः नाम त्रिवेणीसङ्गमे तीर्थे तत्त्वमस्यादिलक्षणे स्नायात्तत्त्वार्थभावेन तीर्थनाम्ना स उच्यते इति। किञ्च आश्रमः नाम कः इति चेत् अत्र प्रसिद्धं श्लोकमिदम्। आश्रमग्रहणे प्रौढ आशापाशविवर्जितः यातायातविनिर्मुक्त एव आश्रम उच्यते इति। नमो नमः। नमो नमः। अहं कार्तिकः। अद्य सनातनधर्मस्य विकासार्थं किञ्च अद्वैतवेदान्तस्य प्रचारार्थं श्रीमच्छङ्करभगवत्पादेन मठचतुष्टयं निर्मितं। तेषु गोवर्धनमठविषये प्रेजेण्टेशन् द्वारा संक्षेपेण किञ्चित् वच्मि। ओडिशाप्रदेशस्य पुरीधामे स्थितमिदं गोवर्धनाख्यं मठम्। मठमिदं जगन्नाथमन्दिरेण सह सम्बद्धम्। अस्य मठस्य प्रथमाचार्यः पद्मपादाचार्यः। मठमिदं ऋग्वेदे अर्पितम्। अस्य मठस्य महावाक्यं भवति प्रज्ञानं ब्रह्म इति। मठमिदं पूर्वाम्नायः इत्यनेन अपि आख्यायते। अत्र पूज्यः देवः जगन्नाथः, देवी च विमला। महादधिः अस्य मठस्य महातीर्थः। अस्मिन् मठे प्रकाशनाम्ना ब्रह्मचारी दृश्यते। तद्विषये उच्यते स्वयं ज्योतिर्विजानाति योगयुक्तिविशारदः तत्त्वज्ञानप्रकाशेन तेन प्रोक्तः प्रकाशकः। किञ्च अत्र भोगबारः इति सम्प्रदायः दृश्यते। तद्विषये श्लोकमेकं प्रसिद्धं। भोगो विषय इत्युक्तो वार्यते येन जीविनां सम्प्रदाययतीनां च भोगबारः उच्यते इति। आचार्यनिर्मितस्य दशनामीसम्प्रदायस्य अत्र भेदद्वयं दृश्यते। तद्यथा वनम् आरण्यं च। तत्र वनमिति सम्प्रदायविषये उच्यते सुरम्ये निर्जने स्थाने वने वासं करोति यः आशाबन्धविनिर्मुक्तो वननामा स उच्यते। किञ्च आरण्यम् इति सम्प्रदायविषये उच्यते अरण्ये संस्थितो नित्यम् आनन्दे नन्दने वने त्यक्त्वा सर्वमिदं विश्वम् आरण्यं परिकीर्त्यते इति सम्। हरिः ओं। नमो नमः। अहं सोमनाथः, स्नातकोत्तरद्वितीयवर्षीयोऽहम्। अहमधुना श्रीमच्छङ्करभगवत्पादप्रतिष्ठित ज्योतिर्मठविषये संक्षेपेण आलोचयामि। मठमिदं ज्योतिर्मठाम्नायः इति नाम्नापि अभिधीयते। उत्तराखण्डस्य वदरिकाश्रमे स्थितमिदं ज्योतिर्मठम्। अस्य मठस्य प्रथमाचार्यः आसीत् तोटकाचार्यः। मठमिदम् अथर्ववेदे अर्पितम्। अस्य मठस्य महावाक्यमस्ति अयमात्मा ब्रह्म इति। मठमिदम् उत्तराम्नायः इत्यनेन अपि आख्यायते। अत्र पूज्यः देवः नारायणः, देवी च पूर्णगिरिः। अलकानन्दः अस्य मठस्य महातीर्थः। अस्मिन् मठे ब्रह्मचारी आनन्दनाम्ना आख्यायते। तद्विषये उच्यते सत्यं ज्ञानमनन्तयो
नित्यं ध्यायते तत्त्ववित् स्वानन्दे रमते चैव आनन्दः परिकीर्त्यते इति। किञ्च अस्य मठस्य सम्प्रदायः आनन्दवारः। तद्विषये उच्यते आनन्दो हि विलासश्च वार्यते येन जीविनां सम्प्रदायो यतीनाञ्च आनन्दवारः स उच्यते। श्रीमच्छङ्कराचार्यप्रतिष्ठितस्य दशनामि सम्प्रदायस्य भेदत्रयमत्र दृश्यते। तद्यथा गिरिः पर्वतः सागरश्च। गिरिविषये उच्यते वासो गिरिवने नित्यं गीताध्ययनतत्परः गम्भीराचलबुद्धिश्च गिरिनामा स उच्यते इति। किञ्च पर्वतविषये उच्यते वसन् पर्वतमूलेषु प्रौढं ज्ञानं विभर्ति यः सारासारं विजानाति पर्वतः परिकीर्त्यते। अधुना सागरविषये उच्यते तत्त्वसागरगम्भीरज्ञानरत्नपरिग्रहः मर्यादां वै न लङ्घ्येत सागरः परिकीर्त्यते। हरिः ओं नमो नमः। अहं सुजयः आचार्य द्वितीयवर्षीयोऽहम्। अद्वैततत्त्वस्य प्रतिष्ठाय भगवता शङ्कराचार्येण भारतवर्षस्य चतुर्षु दिक्षु मठचतुष्टयं प्रतिष्ठापितं। तेषु प्रतिष्ठापितमठचतुष्टयेषु अन्यतमं विद्यते शृङ्गेरीमठम्। अहं तत् शृङ्गेरीमठविषये किञ्चित् वक्तुकामोऽस्मि। कर्णाटकस्य तुङ्गभद्रायाः नद्याः समीपस्थं मठम् इदं शृङ्गेरीमठनाम्ना अभिधीयते। अस्य मठस्य तीर्थस्थानं भवति तुङ्गभद्रा, यतोहि तत् दर्शनयोग्यं किञ्च समीपस्थं विद्यते। एतत् मठस्य प्रथम आचार्यः श्रीशङ्कराचार्यशिष्यः सुरेश्वराचार्यः। यजुर्वेदसम्बद्धं मठम् इदं विद्यते, तस्मात् अत्र यजुर्वेदीय बृहत् आरण्यक उपनिषदः अहं ब्रह्मास्मीति महावाक्यं श्रूयते। भगवतः विष्णोः आदिवराह अवतारः अत्र आराध्यदेवः, किञ्च देवी कामाक्षी चैतन्यनाम्ना ब्रह्मचारी च श्रूयते। तद्विषये उच्यते चिन्मात्रं चैत्यरहितम् अनन्तम् अजरं शिवं यो जानाति स वै विद्वान् चैतन्यं तद्विधीयते। किञ्च सम्प्रदायः भूरिवारः। तद्विषये उच्यते भूरिशब्देन सौवर्ण्यं वार्यते येन जीविनां सम्प्रदाययतीनां च भूरिवारः स उच्यते इति। अत्र दशनामी सम्प्रदायस्य भेदत्रयं प्राप्यते। सरस्वतीसम्प्रदायः, भारतीसम्प्रदायः, पुरीसम्प्रदायश्च इति। तत्र सरस्वतीसम्प्रदायविषये उच्यते सर्वज्ञानतरो नित्यं सर्ववादिकवीश्वरः संसारसागरासारहन्ता हि सरस्वती। किञ्च भारतीसम्प्रदायविषये उच्यते विद्याभरेण सम्पूर्णः सर्वभारं परित्यजन् दुःखभारं न जानाति भारती परिकीर्त्यते। पुरीसम्प्रदायविषये उच्यते ज्ञानतत्त्वेन सम्पूर्णः पूर्णतत्त्वपदे स्थितः परब्रह्मतरो नित्यं पुरीनामा स उच्यते इति। धन्यवादः। श्री शङ्कराचार्यैः प्रतिष्ठापितानां चतुर्णां मठानां विषये सुष्ठु प्रतिपादयद्भ्यः सुहृद्भ्यः धन्यवादाः। अधुना संस्कृतभाषायाः माहात्म्यं, साम्प्रतिके काले तस्याः उपयोगश्च इत्येतेषां विषयाणाम् आलोचनाय नयनचौधुरी सम्प्रार्थ्यते। श्री गुरुभ्यो नमः। सर्वेभ्यः संस्कृतानुरागेभ्यः संस्कृतसप्ताहस्य हार्दिक अभिनन्दनानि व्याह्रियन्ते। अस्यां पुण्यतिथौ गङ्गाजलेन गङ्गापूजावत् संस्कृतभाषया निरूपितानि कानिचन वैज्ञानिकतत्त्वानि उपस्थाप्यन्ते। भारतभूमौ प्राचीनकालतः एव गणित, ज्योतिष, आयुर्वेद, खगोलविज्ञान, वास्तुविज्ञान, कृषिविज्ञान,
पर्यावरणविज्ञानादिविषये प्रभूतं ज्ञानं निबद्धं वर्तते। वृक्षाः प्राणवन्तो भवन्ति इत्यस्य आविष्कारकः जगदीशचन्द्र बसुमहोदयः इति अस्माभिः सर्वैरेव ज्ञायते, किन्तु तत् सहस्राधिकवर्षेभ्यः पूर्वमेव मनुस्मृतौ निरूपितं। तथा हि तमसा बहुरूपेण वेष्टिता कर्महेतुना अन्तःसंज्ञा भवन्ति एते सुखदुःखसमन्विताः इति। गणितशास्त्रे पाइथागोराससिद्धान्तनाम्ना प्रचलितोऽयं नियमः पाइथागोरासात् सहस्राधिकवर्षेभ्यः पूर्वमेव बौधायनेन आविष्कृतः। पाइथागोरासमहोदयस्तु तस्य विस्तारमात्रं चकार। विभिन्नाकाराणां यज्ञवेदीनां निर्माणे एतस्य सिद्धान्तस्य उपयोगः क्रियते स्म। गणितशास्त्रं तु शून्यं विना शून्यम् एव। वेदं विना यथा हिन्दुधर्मस्य कल्पनम् असम्भवं तथैव शून्यं विना गणितशास्त्रस्य शून्यस्य अवधारणापि सर्वप्रथमं संस्कृतवाङ्मये एव प्राप्यते। आधुनिकवैज्ञानिकैः पायित्यस्य मूल्यं 3.1416926 इति निश्चितम्। आर्यभट्टस्य आर्यभटीयग्रन्थे पायित्यस्य मूल्यं 3.1416 इति बहु पूर्वमेव निश्चितम्। तस्मिन् एव ग्रन्थे आर्यभट्टः सर्वादौ प्रतिपादितवान् यत् पृथिवी सूर्यं परितः परिभ्रमति इति। चिकित्साशास्त्रे सम्प्रति त्वक्प्रत्यारोपणम् इति यत् उच्यते तदपि भारतीयानाम् एव आविष्कारः। सुश्रुतसंहितायां त्वक्प्रत्यारोपणस्य वर्णनं सर्वादौ कृतं वर्तते। कर्णाटके विद्यमानाः स्पर्शरहिताः स्तम्भाः, अनन्तपुरीस्थाः सप्तस्वरप्रभवाः, मण्डपधाराः स्तम्भाः, देहलीस्थः लौहस्तम्भः, कोणार्क देवालयः इत्यादीनि भारतीयवास्तुविद्यायाः गरिमानं प्रमाणीकुर्वन्ति। भारतीयसंस्कृतं संस्कृतिश्च महावैज्ञानिकस्य ऐन्स्टैन् महोदयस्यापि अनुप्रेरणा अस्ति, किन्तु केचन अल्पमतयः भारतीयाः आत्मानं वैज्ञानिकमन्यमानाः भारतीयसंस्कृतेः दर्शनस्य च अवमाननं कुर्वन्ति। सम्प्रति अन्तरिक्षविज्ञानेपि संस्कृतभाषायाः उपयोगः दृश्यते। अन्ते एतदेव वक्तुमिच्छामि यत् यदि संस्कृतभाषां न जानीमः तर्हि तद्भाषया निबद्धं ज्ञानमपि ज्ञातुं न पारयामः। जयतु संस्कृतम्। संस्कृते ज्ञानराशिः इति विषयम् आधारीकृत्य भाषणं कृतवते नयनाय धन्यवादाः। तत्सकाशात् वयं संस्कृतस्य माहात्म्यं कीदृशम् इति ज्ञातवन्तः। संस्कृतभाषया विरचितानि यथा विविधानि काव्यानि सन्ति तथैव तत्र नीतिश्लोकाः सुभाषितानि अपि समुपलभ्यन्ते। अद्यत्वेपि वयं सुभाषितानां व्यवहारं कुर्मः। एतादृशानामेव केषाञ्चन सुभाषितानां पाठाय देवकुमारपूजारी सम्प्रार्थ्यते। नमः सर्वेभ्यः। प्रचलिते अस्मिन् संस्कृतसप्ताह महोत्सवे संस्कृतसाहित्यनिधेः प्रबालतुल्यानां सुभाषितानां कानिचन सुभाषितानि प्रस्तौमि। अहन्यहनि भूतानि गच्छन्तीह यमालयं शेषास्थायित्वमिच्छन्ति किमाश्चर्यमतः परम्। अर्थात प्रतिदिनं जीवाः मृत्युं प्राप्नुवन्ति तथापि शेषाः जीवाः जीवितुमिच्छन्ति, एतदेव आश्चर्यम्। अनन्तरं यथा चत्वारो धनदायदाः धर्माग्निनृपतस्कराः तत्र ज्येष्ठावमानेन त्रयः कुप्यन्ति सोदराः। अर्थात धर्मः, अग्निः, राजा, चोरः एते चत्वारः धनस्य समभागिनः सन्ति। एतेषु ज्येष्ठः
धर्मः यदि अवमानितः भवति अर्थात् धनस्य सदुपयोगः धर्मकार्ये न भवति तदा अन्ये त्रयः क्रोधं प्राप्य तद्धनम् आहरन्ति। अनन्तरं यथा राज्ञी धर्मिणी धर्मिष्ठाः पापे पापासमे समाः राजानमनुवर्तन्ते यथा राजा तथा प्रजाः। अर्थात परिपालकाः धर्ममार्गे चलन्ति चेत् प्रजाः अपि धर्ममार्गे एव चलिष्यन्ति। यदि परिपालकाः दुर्मार्गगामिनः भवन्ति तर्हि प्रजाः अपि दुर्मार्गे एव चलिष्यन्ति। अर्थात प्रजाः सर्वदा पालकान् अनुसरन्ति। अनन्तरं प्रस्तावसदृशं वाक्यं स्वभावसदृशीं क्रियाम् आत्मशक्तिसमं कोपं यो जानाति स पंडितः। अर्थात समयोचितं वाक्यं स्वभावोचितं कार्यं स्वस्य शक्त्यनुसारं कोपं च यः ज्ञात्वा व्यवहरति स एव पंडितः भवति। अनन्तरं च तृणानि भूमिरुदकं वाक्चतुर्थी च सुनृता एतान्यपि शताङ्गेः नोच्छिद्यन्ते कदाचन। अर्थात अतिथये अन्नं प्रदातुं न शक्नोति चेदपि धर्मपरस्य गृहस्थस्य गृहे अतिथेः विश्रान्त्यर्थं स्थानं शयितुं शय्या तृष्णानिवारणार्थं पेयं प्रियवाक्यानि च अवश्यं भवेयुः। एवं प्रकारेण सुभाषितानि समाप्तानि। नमः सर्वेभ्यः। सुभाषितपाठकाय देवकुमाराय धन्यवादाः। अधुना अस्य कार्यक्रमस्य समाप्तिस्थले वयं समागताः। समाप्तेः प्राक् कृतज्ञताज्ञापनं क्रियते। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य अस्य प्रतिकुलाधिपतीन् श्रीमदात्मप्रियानंद स्वामिपादान् आदौ कार्तज्ञेन स्मरामः। तेषामेव प्रोत्साहेन मार्गदर्शनेन च वयं संस्कृतविभागच्छात्राः विविधान् मनोहरान् कार्यक्रमान् आयोजयामः। प्रतिसप्ताहं अस्मद्विभागे आयोज्यमानायां मानसोल्लासिनी परिषदि अपि श्रीचरणानां निष्कल्मषं प्रेम एव उपोद्बलकम्। अस्माकम् अध्ययने स्पर्धासु क्रीडायां प्रार्थनादिषु सर्वत्र स्वामिचरणानां दिग्दर्शनं वाञ्छन्तो वयं सादरं सश्रद्धं च तान् प्रणमामः। अस्माकं मानितविश्वविद्यालयस्य कुलपतिचरणान् छात्रवत्सलान् श्री सर्वोत्तमानंद स्वामिपादांश्च सश्रद्धं प्रणम्य तान् प्रति कार्तज्ञं प्रकटयामः। पुनः अत्र अधीयमानानां समेषामपि छात्राणाम् आचार्याणां परिसरस्य च सदा शुभाकांक्षिणः संस्कृतदर्शनविभागस्य अध्यक्षपदम् अलङ्कुर्वन्तः मान्याः यतिवराः विद्वांसः जपसिद्धानन्दस्वामिपादाः सश्रद्धं प्रणम्यन्ते। ततः अस्मद्विभागस्य सम्मान्याः अहर्निशं छात्रकल्याणाय विभागे सेवमानाः छात्राणाम् अतिप्रियाः विद्वांसः अध्यापकाश्च कार्तज्ञेन स्मर्यन्ते। विभागस्य सेवाव्रतिनः कर्मचराः ये अहर्निशं परिश्राम्यन्ति सर्वेषु कार्यक्रमेषु च तद्गतभावेन कार्याणि साधयन्ति ते सर्वेपि अस्माभिः प्रीतिपूर्वकं कार्तज्ञेन स्मर्यन्ते। साक्षात् पारम्पर्येण वा सहकृतवद्भ्यः सर्वेभ्यः सश्रद्धं धन्यवादाः। अधुना समाप्तिगीतं सर्वैः सम्भूय गीयते। अनेन गीतेन कार्यक्रमः अयं समाप्तिमेष्यति। सर्वेभ्यः नमस्कारः।
भगीरथ
सम्प्रति शान्तिमन्त्रपाठेन अयम् आन्तर्जालीयकार्यक्रमः समाप्यते। ॐ